गाइस अभी मैं तैयार हो चुका हूँ पूजा में बैठने के लिए। धोती पहन ली है और सब कुछ तैयार हो चुका हूँ। अब पूजा में बैठूंगा। ओम नमो विष्णु विद्महे तन्नो विष्णु प्रचोदयात् ओम विनय सन्तु प्रदक्षिणा पठेबदे ओम दानि दानि ह बापानि जन्मन प्रदक्षिणानि च तानि तानि विनय सन्तु प्रदक्षिणा ओम दानि दानि ह बापानि जन्मन प्रदक्षिणानि च तानि तानि विनय सन्तु प्रदक्षिणा पठेबदे ओम दानि दानि ह बापानि जन्मन प्रदक्षिणानि च तानि तानि विनय सन्तु प्रदक्षिणा पठेबदे ओम दानि दानि ह बापानि जन्मन प्रदक्षिणानि च तानि तानि विनय सन्तु प्रदक्षिणा पठेबदे।